जय श्रीमन्नारायण। ओम देवदेवोत्तमस्य जयकुटुम्बनाय दक्षिणाहर्दम् अवतीर्णस्य श्री भूनीला समेत श्री लक्ष्मीनारसिंहस्वामिनः दिव्यसन्निधौ श्रीमान् श्रीमतः गोत्रोद्भवस्य कोण्डमुत्सर गोत्रोद्भवस्य संपंगी आञ्जनेयनामधेयस्य धर्मपत्नी समेतस्य सकुटुम्बस्य वराहस्य क्षेमस्थैर्यधैर्यवीर्यविजय अभय आयुरारोग्यैश्वर्यार्धस्वदेव्याः अनंतानंतभोगोस्तु स्वस्ति। जय श्रीमन्नारायण। పుట్టినరోజు జరుపుకుంటున్నటువంటి సంపంగి ఆంజనేయులకి జన్మదిన శుభాకాంక్షలు। ఇలాంటి పుట్టినరోజులు మరెన్నో జరుపుకోవాలని వారికి వారి కుటుంబ సభ్యులందరికీ కూడా శ్రీ లక్ష్మీ నరసింహస్వామి దివ్య మంగళాశాసనములతో ఓం यो वैतां ब्रह्मणो वेदामृतेनामृताम्बुरी तस्मै ब्रह्म च ब्रह्मा च आयुकीर्तिं प्रजान् ददुः भागदेनैवेनं प्रणयति ब्राह्मणार्षेय उद्धरे ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवेनं देवताभिरुद्धरति यावतीर्वै देवतास्ता सर्वा वेदविधिब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवे दिवे नमस्कुर्यान्न श्रीलङ्कीर्तये देतये देवता प्रीणाति पर्याप्यानन्तरायाय सर्वस्तोमोतिरात्रमुत्वं भवति सर्वस्याप्ने सर्वस्तयुक्ते सर्वमेव तेनाप्नोति सर्वं जयति। ओम् श्री श्रीनिवास कुलदैवतन्नः श्री श्रीनिवास भरदैवतन्नः श्री श्रीनिवास भरन्दरन्नः श्री श्रीनिवास भरमाङ्गतिर्नः देवदेवस्य अनन्तानन्तभोगोऽस्तु अथ शान्तिरस्तु पुष्टिरस्तु अभिज्ञमस्तु आयुष्यमस्तु आरोग्यमस्तु धनधान्याभिवृद्धिस्तु सर्वसम्पदमस्तु सर्वशोभनमस्तु इष्टकाम्यार्थफलसिद्धिरस्तु वृत्तिव्यापारवृद्धिरस्तु सर्वे जना सुखिनो भवन्तु वंशाभिवंशावृद्धिरस्तु गोत्राभिगोत्रावृद्धिरस्तु श्री पर्वतापुर लक्ष्मी नरसिंहस्वामी अनुग्रह कृपा कटाक्ष सिद्धिरस्तु तथास्तु तथास्तु तथास्तु। जय श्रीमन्नारायण।